नमस्ते प्रिय प्रेक्षकाः। अत्र भगवद्गीतायां प्रथम अध्याये अर्जुनविषादयोगे चतुर्थपञ्चम षट् श्लोकाः। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराडश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितान काशिराजश्च वीर्यवान् पुरुजित्कुन्दिभोजश्च शाभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथाः। अथ अन्वयः। अत्र महेश्वासा युधि भीमार्जुनसमाः शूराः युयुधानः वीराडः च महारथः द्रुपदः च दृष्टकेतुः चेकितानः वीर्यवान् काशिराजश्च पुरुजित् कुन्दिभोजश्च नरपुङ्गवः शैब्यश्च विक्रान्तः युधामन्युश्च वीर्यवान् उत्तमौजा च सौभद्रः द्रौपदेयश्च सर्वे एव महारथाः सन्ति। अथ दुर्योधनः आचार्यं द्रोणं प्रति इत्थं कथयति। हे द्विजोत्तम, अस्मिन् पाण्डवसैन्ये धन्युनः युधि भीमार्जुनसमानशूराश्च सन्ति। सात्यकी विराटराजा द्रुपदः दृष्टकेतु चेकितानः काशिराजा कुन्दिभोजः उत्तमौजः अभिमन्युः प्रतिविन्ध्य सुतसोमप्रभृतयः पाञ्चालिपुत्राश्च सन्ति। ते सर्वे अपि महारथाश्च। धन्यवादः।